हरि ओं चन्द्रमा मनसो जातशिक्ष्मोः सूर्यो अजायत। श्रोत्र नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शिव सङ्कल्पः भवानि च पुष्पाञ्जलिर्मया तद्मान्नो वाचमुषतीषु नोतु स्वार्गेभ्यै नमः। करणम् स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषतार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। शान्तिः। ॐ नम नमस्ते गणपतये। ऊर्ध्वात्ताते अवाधरात्ताते सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मिकेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः। याश्च देहस्त इषवः पराता भगवो वप।